दक्षिणो स्पृष्ट्वा च्युतान् केशान् नखान् च स्पृष्ट्वा स्नात्वा भोक्तुमनः भुक्त्वा सुप्त्वा शुद्ध्वा शिरार्चने तदनन्तरं कथ्यामाक्रम्य च आचरणं कृतम्। एतत् अहं नारायणपण्डितस्य गणितकौमुद्यां भद्रगणितम् इति अस्ति तत् इन्स्पिरेशन्तः अहम् एकं बोर्ड् गेम् निर्मितवान्। भद्रगणितं रूल्स् उपयुज्य एव एषा क्रीडा अस्ति। एते पुरतः पृष्ठतः च कर्णेषु एव गन्तुं शक्नुवन्ति। एषः एवं गच्छति उदाहरणार्थम् एषः पृष्ठतः आगच्छति चेत् तस्य प्रत्याशायाः प्रान्त्यगोष्ठिः एनमेव स्वीकरोति। अनन्तरं वयं पुनः तत्र आगत्य पश्यामः। पुनः तत्र आगत्य पश्यामः। सर्वेभ्यः नमस्कारः। मम नाम अनिरुद्धः। अहं कोयम्बतूर् नगरस्य एट्टिमडे स्थाने अखिलभारत अधिवेशने अगस्त्यगुरुकुलस्य न्यासरूपेण मम मित्रैः सह एकां प्रदर्शिनीं स्थापितवान्। तत्र बहूनि चार्ट्स् प्रकल्पाः इत्यादि अहं निर्मितवान्। तत्सर्वम् अधुना पश्यामः। प्रथमम् आचमनम् इति विषये पश्यामः। एषः श्लोकः आचमनं कथं करणीयम् इति विषये अस्ति। उपविष्ट उदङ्मुखः प्राङ्मुखो वा विविक्तस्थो न बहिर्जानुनान्यदृक् अजल्पन्नुत्तरासङ्गी स्वच्छैरङ्गुष्ठमूलकैः नोद्धृतैर्नानतो नोर्ध्वं नाग्निपक्वैर्न पूतिभिः नफेन बुद्बुदक्षारैर्नैकहस्तार्पितैर्जलैः नार्द्रैकपाणिर्नामेध्य हस्तपादो न शब्दवत्। अयं श्लोकः अष्टाङ्गसङ्ग्रहस्य तृतीयाध्याये नवमश्लोकः तथा 11 श्लोकपर्यन्तम् अस्ति। एषः श्लोकः संक्षिप्य वक्तव्यः चेत् उदङ्मुखः उपविष्टः। वयम् उदीचीं दिशाम् इत्युक्ते नार्त् दिशं दृष्ट्वा उपविशामः। प्राङ्मुखः पूर्वदिशाम् इत्युक्ते वेस्ट् दिशिं दृष्ट्वा उपविशामः। विविक्तस्थः अस्माकं समीपे रिक्तं स्थानमेव भवेत्। न बहिर्जानु वयं यदा एवम् उपविशामः अस्माकं हस्तौ जानुनोः अन्तः एव भवेत्, बहिर्न भवेत्। तदनन्तरं नान्यदृक् अजल्पन् भाषणं कुर्वन् न कर्तव्यम्। उत्तरासङ्गी अस्माकं वेष्टी इत्यस्य उपरि अङ्गवस्त्रं भवेत्। स्वच्छ एतस्मात् परं यद्यत् तृतीया विभक्तमस्ति तत् जलम् इत्यस्य विशेषणमस्ति। स्वच्छैः स्वच्छजलेन अङ्गुष्ठमूलकैः अस्माकम् अङ्गुष्ठः नाम थम् तस्य मूलम् अत्र अस्ति। तस्मात् आचमनसमये एवं पातव्यं अङ्गुष्ठस्य मूलात्। नोद्धृतैर्नानतो नोर्ध्वं नाग्निपक्वैः अग्निना उष्णीकृतजलेन आचमनं न कर्तव्यं, तत् अशुभं सूचयति। पूतिभिः इत्युक्ते दुर्गन्धसहितजलेन न कर्तव्यं। न फेन बुद्बुद क्षारैः। फेन इत्युक्ते सोप्, बुद्बुद इत्युक्ते बबल्स्, क्षारैः इत्युक्ते यत्किमपि शुद्धीकरणस्य उपयोगः कर्तुं शक्यः इव तेन जले न कर्तव्यं। तेन जलेन नैकहस्तार्पितैर्जलैः एकहस्तेन न कर्तव्यम् इत्युक्ते जलं वयम् एकहस्तेन सर्वं न स्वीकुर्मः, हस्तद्वयेन एव स्वीकुर्मः। नार्द्रैकपाणिः आर्द्र एकेन एव पाणिं न कुर्मः इत्युक्ते वयं हस्तं प्रक्षाल्य एव आगच्छामः, न तु एवं गत्वा आर्द्रं कृत्वा न आगच्छामः। एकपाणिः इत्युक्ते एकेन हस्तेन न कर्तव्यं। न मेध्य अमेध्य अमेध्य इत्युक्ते यज्ञार्थम् अयोग्यं, तेन जलेन न कर्तव्यम् इत्युक्ते शुचिना जलेन एव कर्तव्यम्। अमेध्य हस्तपादः तस्य अर्थः कः? अस्माकं शरीरं शुद्धं भवेत्। वयं यदा यज्ञार्थं गच्छामः तदर्थं वयं स्नानं सर्वम् अकृत्वा न गच्छामः खलु, वयं बहु शुद्धं भूत्वा गच्छामः खलु, तथा एव आचमनमपि कर्तव्यं। न शब्दवत्, शब्दं कुर्वन् न कर्तव्यम् इत्युक्ते सिप्पिङ्ग् शब्दः सर्वं न आगन्तव्यः। अधुना कदा कर्तव्यम् इति अयं श्लोकः वर्तते।
स्पृष्ट्वा धातून्मलानश्रु वसाकेशनखांश्च्युतान् स्नात्वा भोक्तुमना भुक्त्वा सुप्त्वा क्षुत्वा सुरार्चने रथ्यामाक्रम्य चाचामेत् इति एतस्य श्लोकस्य अनुवर्तनमेव एषः श्लोकः। अत्र किम् अस्ति इत्युक्ते स्पृष्ट्वा धातून्, सप्तधातून् स्पृष्ट्वा। सप्तधातवः के? रसासृङ्मांसमेधोस्थि मज्जा शुक्राणि धातवः। रसं, रक्तं, मांसं, मेदम्, अस्थि, मज्जं तथा शुक्रम्। एतान् सप्तधातून् स्पृष्ट्वा स्पर्शनं कुर्मः चेत् आचमनं कर्तव्यं। मलान् स्पृष्ट्वा इत्युक्ते मलमूत्रम् इत्यादि स्पृष्ट्वा स्पर्शनं कुर्मश्चेत् आचमनं कर्तव्यम्। अश्रु स्पृष्ट्वा रोदनं यदा कुर्मः अथवा यदा निद्रा आगच्छति तदा यानि अश्रूणि आगच्छन्ति तेषां स्पर्शनं कुर्मश्चेत् आचमनं कर्तव्यं। च्युतान् केशान् स्पृष्ट्वा कर्तितान् केशान् स्पृशामः चेत् आचमनं कर्तव्यम्। अस्माकं केशे अपि केशाः सन्ति, शिरसि अपि केशाः सन्ति, तेषां स्पर्शनं कुर्मश्चेत् आचमनं कर्तव्यं वा? न, तत् च्युतम् अस्ति चेदेव आचमनं कर्तव्यम्। च्युतान् नखान् स्पृष्ट्वा अस्माकम् अङ्गुलीतः नखाः बहिर्गताः चेत् तेषां स्पर्शनं कुर्मश्चेत् आचमनं कर्तव्यं। स्नात्वा स्नानं कृत्वा भोक्तुमनाः भोजनात् पूर्वं भुक्त्वा भोजनात् परं सुप्त्वा यदा निद्रां कृत्वा उत्तिष्ठामः ततः परम् आचमनं कर्तव्यम्। वयम् अस्मात् अमेध्यः हस्तपादः न सुप्त्वा वयम् अग्रिमक्षणमेव अस्माभिः अग्रिमक्षणमेव आचमनं न कर्तव्यं। स्नानं कृत्वा तिलकं धृत्वा एतस्मात् कार्यात् अनन्तरमेव कर्तव्यं। क्षुत्वा स्नीजिङ्ग् इति यद्वदामः तत् कुर्मश्चेत् आचमनं कर्तव्यं। सूरार्चने देवपूजायामपि केषाञ्चन जनानाम् आचमनम् अस्ति, तत् कर्तव्यम्। रथ्याम् आक्रम्य एवं मार्गस्य क्रॉसिंग कुर्मश्चेत् तदा आचमनं कर्तव्यम्। अधुना अग्रिमविषयः। अधुनातन आधुनिकविज्ञाने फोटोसिन्थसिस् इति एकम् अस्ति। तत् पूर्वकाले एव अस्माकं श्लोकेषु आसीत्। तस्य प्रकाशसंश्लेषणप्रक्रिया इति कथ्यते। तेन तज्जलमादत्तं जरयत्यग्निमारुतौ आहारपरिणामाच्च स्नेहो वृद्धिश्च जायते। अयं श्लोकः महाभारतस्य शान्तिपर्वणि 64+100तमे सर्गे 18तमः श्लोकः। एतस्य अर्थः कः इत्युक्ते तेन तज्जलम् आदत्तं। केन? मूलेन जलं स्वीकृतं। जरयत्यग्निमारुतौ अग्निमारुतौ जरयति। कः जरयति? पादपस्य अपरभागाः पर्णानि जरयन्ति। ते सूर्यात् प्रकाशं स्वीकुर्वन्ति तथा अस्माकम् अट्मास्फियर्तः वायुमण्डलात् वायुं स्वीकृत्य किं कुर्वन्ति? स्नेहः वृद्धिं च कुर्वन्ति। एतदेव प्रकाशसंश्लेषणप्रक्रिया इति अधुनातनकाले कथ्यते। अधुना अस्माकम् आयुर्वेदे भूदेशः टेरेन् यद्यदस्ति भूदेशस्य श्लोकत्रयं वर्तते। श्लोकान् पश्यामः। आकाशसम उच्छश्च स्वल्पपानीयपादपः शमीकरीरबिल्वार्क पीलुकर्कन्धुसङ्कुलः हरिणैर्क्षपृषगो कर्णखरसङ्कुलः सुस्वादुफलवान् देशो वातलो जाङ्गलस्मृतः। अयं श्लोकः भावप्रकाशः इति ग्रन्थस्य पूर्वखण्डे पञ्चमाध्याये पञ्चमश्लोकः तथा षष्ठः श्लोकः। इतोपि एकः श्लोकः अस्ति। सजाङ्गलः कटुकरसयोनिः। एतत् सूत्रम् अष्टाङ्गसङ्ग्रहस्य 18 30तमः श्लोकः अस्ति। अधुना जाङ्गलदेशः इति विषये पश्यामः। आकाशसमः अस्य प्रकल्पः अत्र अस्ति।
आकाशसमः बहु रिक्तम् आकाशवत् बहु रिक्तं भवति उच्चश्च समुद्रस्तरात् उपरि भवति स्वल्पपानीयपादपः जलं बहु किञ्चिदेव भवति पादपाः अपि न्यूनाः एव भवन्ति किमर्थं जलमस्ति चेदेव पादपाः वर्धनं प्राप्तुं शक्नुवन्ति खलु अतः पादपाः अपि न्यूनाः एव भवन्ति शमी करीर बिल्व अर्क पीलु कर्कन्धु इति एते वृक्षाः तत्र बहवः भवन्ति मृगाः अपि भवन्ति खलु तत्र ते हरिणः एणः ऋक्षः पृषः इत्युक्ते वृषभः गोकर्णः खरः इति मृगाः भवन्ति तेषां मृगाणां चित्रं रचितवान् तत्र च फलानि बहु सुस्वादवः भवन्ति बहु टेस्टी भवन्ति वातलः तत्र वातदोषः बहु अधिकः भवति जाङ्गलः एते सर्वे जाङ्गलदेशस्य विशेषाः सन्ति तदनन्तरम् अग्रिमसूत्रे सजाङ्गलः कटुकरसयोनिः जाङ्गलदेशे कटुरसः बहु अधिकः भवति अग्रिमदेशः अस्ति अनूपदेशः नदी पल्वलशैलाढ्यः फुल्लोत्पलकुलैर्युतः हंससारसकारण्ड चक्रवाकादिसेवितः शशवराह महिषरुरोहि कुलाकुलः प्रभूतद्रुमपुष्पाढ्यो नीलशस्य फलान्वितः अनेकशालिकेदार कदलीक्षु विभूषितः अनूपदेशो ज्ञातव्यो वातश्लेष्मामयार्तिमान् एषः श्लोकः अपि भावप्रकाशस्य पूर्वखण्डे पञ्चमाध्याये द्वितीयश्लोकात् चतुर्थश्लोकपर्यन्तम् एतस्मात् परमेव एते श्लोकाः आगच्छन्ति अष्टाङ्गसङ्ग्रहे अपि एतस्य इतोपि एकं सूत्रं वर्तते सोनूपो मधुररसयोनिः एतत् सूत्रं सजाङ्गलः कटुकरसयोनिः इत्यस्य पूर्वतनमस्ति अधुना अनूपदेशः कथं भवति नदी पल्वल शैलान्ध्यः नद्यः भवन्ति पल्वल इत्युक्ते एतादृशाः कुल्याः भवन्ति शैल इत्युक्ते शिलायाः निर्मितः पर्वताः इत्यादयः एतत् सम्पत्तिरूपेण यस्य अस्ति सः एव नदीपल्वलशैलाढ्यः सः कः अनूपदेशः फुल्लोत्पलकुलैर्युतः तत्र सर्वाणि पुष्पाणि विकसितानि भवन्ति तत्र के पक्षिणः भवन्ति हंसपक्षी सारसपक्षी कारण्डपक्षी चक्रवाकपक्षी इत्यादि पक्षिणः तत्र भवन्ति मृगाः शशः वराहः महिषः रुरुः रोहिः इत्यादि मृगाणां कुटुम्बैः पूरितं भवति एषः देशः तत्र के वृक्षाः भवन्ति तत्र किं भवति प्रभूतद्रुमपुष्पाढ्यः बहूनि सस्यानि तथा पुष्पाणि यस्य सम्पत्तिः अस्ति सः प्रभूतद्रुमपुष्पाढ्यः अनूपदेशः नीलशस्य फलान्वितः तर्कसङ्ग्रहे नीलम् इति वर्णस्य अर्थद्वयं वर्तते अस्माकं सामान्य अर्थमस्ति ब्लू इतोपि अर्थमस्ति ब्लैक् नीलशस्य फलान्वितः सस्यम् इत्युक्ते सस्यमेव सस्यस्य श्यामलः भवति एषः देशः इत्युक्ते तत्र बहूनि सस्यानि सन्ति इति कारणात् उपरितः पश्यामः चेत् बहु कृष्णवर्णं दृश्यते अनेकशालिकेदार कदलीक्षु विभूषितः तत्र अनेकाः शालिकेदाराः इत्युक्ते पैडी फील्ड् कदलीवृक्षाः इक्षु शुगर् केन् इति यद्भवति एतत् बहूनि सन्ति अनूपदेशः ज्ञातव्यः सः वातश्लेष्मा मयार्तिमान् वातः इत्युक्ते वातदोषः श्लेष्मा इत्युक्ते कफदोषः आर्तिमान् इत्युक्ते बहूनि रोगाणि तत्र आगच्छन्ति वयं गच्छामश्चेत् अस्माकं जाङ्गलदेशे रोगाः किञ्चिदेव आगच्छन्ति रोगाः न आगच्छन्ति एव अत्र रोगाः बहवः आगच्छन्ति अग्रिमसूत्रस्य सः अनूपः मधुररसयोनिः तत्र मधुररसयुक्तफलानि खाद्यानि एव प्राप्यन्ते निर्मीयन्ते च
अग्रिमदेशः अस्ति साधारणदेशः। संसृष्टलक्षणो यस्तु देशस्साधारणो मतः समास्साधारणो यस्मात् शीतवर्षोष्णमारुताः समता तेन दोषाणां तस्मात् साधारणो वदः। एषः श्लोकः अस्य अग्रिमश्लोकः। सो इतोपि साधारणदेशे द्विधा विभागः कृतः, अनूपसाधारणः जाङ्गलसाधारणश्च। तस्य श्लोकः कः? अत एव चानूपसाधारणो जाङ्गलसाधारणश्च विकल्प्यः तयोराद्यो लवणाम्लयोर्योनिरित्यरश्चेतनयोः। एतत् सूत्रम् अष्टाङ्गसङ्ग्रहस्य सूत्रस्थाने अष्टादशोऽध्याये 31तमः श्लोकः। अस्य अग्रिमं सूत्रम्। सो अत्र किम् अस्ति? यस्मिन् देशे लक्षणं सर्वम् इत्यादि उक्तलक्षणानि मिश्रितानि भवन्ति सः साधारणदेशः इति ज्ञातः। समाः शीतवर्षोष्णमारुताः यस्मात् सः साधारणः। इत्युक्ते शीतं, वर्षा, उष्ण आतपः, तदनन्तरं वायुसञ्चारः, एतत् सर्वं यत्र समः भवति सः एव साधारणः। समता दोषाणां तेन दोषाणां समता, तस्मात् साधारणः देशः वरः। ओके, अत्र शीतवर्षोष्णमारुताः समाः यतः भवन्ति तस्मात् दोषाणामपि समता भवति, त्रिदोषाणामपि समता भवति। अतः तत्र रोगाः आगच्छन्ति न आगच्छन्ति, तत् न्यूट्रल् भवति। तस्मात् साधारणदेशः एव श्रेष्ठः। तत्र द्विविधः, अनूपसाधारणदेशः, जाङ्गलसाधारणदेशश्च। अत्र अनूपदेशस्य कृते हरितवर्णे लिखितमस्ति, जाङ्गलसाधारणदेशस्य कृते कृष्णवर्णेन लिखितमस्ति। पूर्वतनसूत्रेषु वयं कुत्र कुत्र कः रसः भवति इति दृष्टवन्तः। अत्र अनूपसाधारणदेशे लवणरसः तथा अम्लरसश्च भवति। इतरयोः अधुना यद् जाङ्गल इत्युक्ते साधारणदेशे यत् त्यक्तमस्ति इत्युक्ते जाङ्गलसाधारणदेशस्य कृते त्यक्तरसाः भवन्ति। के रसाः उक्ताः? कटुरसः, मधुररसः, लवणरसः तथा अम्लरसः। इतोपि कषायरसः, तिक्तरसश्च अवशिष्टौ। तस्मात् जाङ्गलसाधारणदेशस्य कृते तौ रसौ भवतः। अधुना वयं विज्ञानं समापितवन्तः, गणितस्य लोकं प्रविशामः। अधुनातनकाले पै इति एकं बहु प्रसिद्धमस्ति। तत् 3.14 इति आरभ्यते। तत् अस्माकम् आचार्यैः पञ्चमशतके एव अन्विष्टं। तस्य आधारः एषः श्लोकः। 4,100 द्वाषष्टिस्तथा सहस्राणाम् अयुतद्वयस्य विष्टम्भस्यासन्नो वृत्तपरिणामः। 4,100 तत्र समीकरणं लिखितमस्ति। एतत् आर्यभटस्य आर्यभटीयग्रन्थे वर्तते। 4,100 इत्युक्ते 100 + 4 104, अष्टगुणम्, अष्टवारं तदेव। इत्युक्ते 104 × 8 तदस्ति 832। द्वाषष्टिः तथा सहस्राणां सहस्र द्वाषष्टिः इत्युक्ते द्वाषष्टिः इत्यस्य सहस्रेण गुणनं, तदस्माकं द्वाषष्टिसहस्रं ददाति। अधुना वयं 4,100 अष्टगुणं तथा द्वाषष्टिः सहस्राणां च योजनं कुर्मः चेत्, सङ्कलनं कुर्मश्चेत् अस्माकं कृते 32,800+2,000+ प्राप्यते। अधुना अयुतद्वयम् इत्युक्ते, अयुतम् इत्युक्ते 10,000, 10,000 अयुत, तद् 10,000 अस्ति। इत्युक्ते अयुतद्वयं, सो 20,000। अस्माकं पूर्वं या संख्या लब्धा तां संख्यां वयं 20,000 भागहारं कुर्मश्चेत् अस्माकं कृते 3.1,4,1,6 इति संख्या प्राप्यते। एषा का? अयुतद्वयस्य विष्टम्भस्य च वृत्तस्य च आसन्नः परिणामः। सो वृत्तं नाम सर्कल इत्यस्य अप्राक्सिमेट् एरिया अस्ति। आसन्नः इत्युक्ते अप्राक्सिमेट्।
तथा च पै इव इतोपि एकं बहु प्रसिद्धमस्ति पैथागरस् थियरम्। तत् किमस्ति? a² + b² = c² इति समीकरणं। तदपि अस्माकम् आचार्यैः पूर्वमेव दृष्टं। तस्य सूत्रमस्ति दीर्घचतुरस्रस्याक्ष्णया रज्जुः पार्श्वमानी तिर्यङ्मानी च यत् पृथग्भूते कुरुतस्तदुभयं करोति। एतत् बौधायनस्य शुल्बसूत्रेषु वर्तते। सः 8मशतकात् पूर्वम् आसीत्। अधुना एतद्वयं विश्वलैस् कर्तव्यम् अस्माभिः चेत् दीर्घचतुरस्रस्य एकस्य आयतस्य इत्युक्ते रेक्टाङ्गल् इत्यस्य पार्श्वमानी तिर्यङ्मानी च, पार्श्वमानी नाम किं? हैट् अस्ति एतत्। अधुना एतदेव रेक्टाङ्गल् इति स्वीकुर्मश्चेत् एवं स्थापयामः। तस्य पार्श्वमानिना निर्मितः वर्गः इत्युक्ते अत्र 4 इंचस् वर्तते, एतत् 4 इंचस् स्क्वेर्, तस्मात् 16 इंचस् सन्ति अत्र, 16 बाक्सस्। तिर्यङ्मानी, तिर्यक् नाम हरिज़ाण्टल्, एतदस्ति विड्त्, तेन निर्मितः वर्गः कः? 3 इंचस् स्क्वेर्, तदस्ति 9 वर्गाः। यत् पृथग्भूते कुरुतः, तौ वर्गौ पृथग्भूते यत् क्षेत्रफलं ददतः तत् क्षेत्रफलम् अस्य आयतस्य कर्णेन इत्युक्ते डायगनल् इत्यनेन निर्मितः वर्गः दास्यति। अधुना पश्यन्तु, अत्र 16 अस्ति, अत्र 9 अस्ति। एतदेव a² इति स्वीकुर्मः, एतदेव b² इति स्वीकुर्मश्चेत् c² अस्ति 25 इत्युक्ते 5²। तस्मात् अस्य कर्णस्य लेन्त् 5 इंचस् भवति। अस्तु, अधुना मम प्रियविषयं भद्रगणितं पश्यामः। इष्टाशा प्रथमे कोष्ठे श्रेढ्यङ्कं प्रथमं न्यसेत्, तत्प्रत्याशा प्रान्त्यकोष्ठ समीपभवने ततः अस्मादल्पश्रुतिगृहेष्वङ्कानेकाधिकान् लिखेत्। कर्णकोष्ठे पुरस्साङ्के तत् स्यात् पादप्रपूरणं, तत्पृष्ठगान् पुनश्चैवं पादानां पूरणं क्रमात् अथवैवं भवन्त्यस्मिन् भेदा भद्रे च वैषमे। एतत् नारायणपण्डिताचार्यस्य गणितकौमुदी नामके ग्रन्थे वर्तते। वयम् अधुनातनकाले म्याजिक् स्क्वेर् इति यद् वदामः तदेव भद्रगणितं। वयम् एवम् अन्तिमवाक्यं पश्यन्तु, भेदा भद्रे च वैषमे। भद्रगणिते प्रभेदत्रयं वर्तते, समगर्भं, विषमगर्भं, विषममिति। तत्र नारायणपण्डिताचार्येण उक्तः अयं नियमः अल्पश्रुतिः इति कथ्यमानः। सः विषमभद्रेषु एव कार्यं करोति। एषः विषमभद्रः एव, त्रयाणां वर्गः। सो अत्र वयं 4 दिशः सन्ति इति जानीमः। इष्टाशा प्रथमे कोष्ठे, भवान् एकाम् आशां स्वीकरोतु, भवतः इष्टाशाम्। अधुना सुलभं कर्तुं अहम् उत्तरदिशीं स्वीकरोमि, नार्त् एव मम इष्टाशा। प्रथमे कोष्ठे, प्रमुखकोष्ठे इत्युक्ते अत्र कोष्ठत्रयं वर्तते, एतत् त्रिवर्गः अस्ति इति कारणात् तस्य मध्यमकोष्ठे भवतः प्रथमं श्रेढ्यङ्कं न्यसेत्। श्रेढी नाम लिस्ट्। सो भवतः श्रेढी अत्र 9 सङ्ख्याः सन्ति इति कारणात् 1 तः 9 पर्यन्तं भवितुमर्हति, 2 तः 10 पर्यन्तं भवितुमर्हति। एवं यावत् श्रेणी अस्ति तस्याः प्रथमसङ्ख्यां भवतः इष्टाशायाः मध्यमकोष्ठे लिखतु। सो अहं 1 to 9 एव स्वीकरोमि, एकं लिखामि। एतत् प्रथमविषयः अस्ति, प्रथमम् एतत् जानीमः। इष्टाशायाः मध्यमकोष्ठे लिस्ट् इत्यस्य प्रथमं सङ्ख्यां स्थापयामः। तत् प्रत्याशा प्रान्त्यकोष्ठसमीपभवने, वयं नार्त् स्वीकृतवन्तः खलु। नार्त् इत्यस्य उत्तरस्य प्रत्याशा अस्ति दक्षिण। सो अत्र या सङ्ख्या अस्ति सा दक्षिण दिशः प्रान्त्य नाम एक्स्ट्रीम् एण्ड् मध्ये विद्यमानेषु कोष्ठेषु समीपभवनम् इत्युक्ते अत्र न आगच्छति, अत्र अथवा अत्र आगच्छति। तदर्थं वयम् एवम् एकम् एरो अथवा एवम् एकम् एरो रचयितुं शक्नुमः। वयम् एवं गच्छामः अधुना। सो एतत् स्मरन्तु, वयं कस्यां दिशि गतवन्तः इति।
अत्र आगच्छामः चेत् अत्र कोष्ठः नास्ति, अतः अत्र प्रत्याशा इत्युक्ते आपोसिट् डैरेक्षन् मध्ये एक्स्ट्रीम् एण्ड् मध्ये द्वे। तदनन्तरम् अस्मात् अल्पश्रुतिगृहेषु एकाधिकान् अङ्कान् लिखेत्। एतत् मुख्यकर्णः अथवा मुख्यश्रुतिः। कर्णः अथवा श्रुतिः नाम डैग्नल् मेन् द्वयमेव वर्तते बृहत्तमं। तद्विहाय एतादृशम् अन्यत् सर्वम् इत्युक्ते एतत् सर्वम् अल्पश्रुतिः अस्ति, अल्पकर्णः इत्यपि कथ्यते। वयम् इतः परम् अल्पश्रुतिषु एव गच्छामः। सो वयम् एवं गतवन्तः खलु, सो एवमेव एतदपि एरो अत्र रचयामः। अत्र कोष्ठः नास्ति, तस्य प्रत्याशायाः प्रान्त्यकोष्ठं 3। कर्णकोष्ठे पुरस्साङ्के तस्यात् पादप्रपूरणं पुरः साङ्के कर्णकोष्ठे सति तत् पादप्रपूरणं स्यात्। सो यदि वयं कर्णकोष्ठं डैग्नलि गच्छामः, तत्र संख्या वर्तते पूर्वमेव 1, वयं तत्र संख्यां लिखितुं न शक्नुमः, अतः पादप्रपूरणम् इति विषयं कुर्मः। अत्र भद्रगणिते नियमत्रयं वर्तते। वयं प्रथमनियमं दृष्टवन्तः। वयम् अत्र गच्छामः चेत् कोष्ठः नास्ति चेत् तस्य अत्र वयं कुत्र गच्छामः तस्य प्रत्याशायाः प्रान्त्यकोष्ठं गच्छामः। अधुना एतत् पादप्रपूरणम् इति द्वितीयनियमम्। अस्माभिः एतदेव अत्रैव वयं स्मः। अस्माभिः अत्र गन्तव्यम्, अत्र गन्तुं न शक्यते, अतः वयं यत्र स्मः तस्य प्रत्याशां गच्छामः। सो अस्माकम् इष्टाशा उत्तरा, तस्य प्रत्याशा अस्ति दक्षिणा। सो अस्माकं कोष्ठस्य प्रत्याशां दक्षिणां गच्छामः। सो 4, तदनन्तरं पुनः अत्र 5, पुनः अत्र 6। तदनन्तरं तृतीयनियमम् अस्ति एतत्। अत्र गन्तव्यम्, अत्र गच्छामः चेत् पुनः अत्रैव आगन्तव्यं प्रथमनियमानुसारं, परन्तु अत्र कोष्ठः नास्ति, अतः पादप्रपूरणं नामकं द्वितीयनियमं कुर्मः। अत्रत्य अस्माकं कोष्ठस्य इष्टाशायाः प्रत्याशां गच्छामः। सो उत्तरा दक्षिणा, अत्र कोष्ठस्य दक्षिणा अस्ति 7। अधुना एतत् कुर्मः चेत् प्रथमनियमानुसारम् 8, तदनन्तरं पुनः 9। अधुना अस्माकं भद्रवर्गः समाप्तः। भद्रगणितस्य विशेषता का इत्युक्ते भवान् कञ्चित् रो कालं डैगनल् किमपि स्वीकरोतु, तस्य योगफलं नाम समानमेव भवति। अत्र पश्यतु, 6 4 10 5 15 1 8 9 6 15 7 5 12 3 15 सर्वत्र 15 एव आगच्छति। अधुना अहं पुनः एकं भद्रवर्गं निर्मितवान्। तत्र तस्यां श्रेढ्यां या प्रथमसंख्या वर्तते, अधुना 1, तस्यां श्रेढ्यां या अन्तिमसंख्या वर्तते सा प्रथमसंख्यायाः एक्स्ट्रीम् आपोसिट् मध्ये एव भवति। सो 1 इत्यस्य आपोसिट् मध्ये एव 9 अस्ति। भवान् 33/33 निर्माणं करोति चेदपि 1 इत्यस्य एण्ड् मध्ये एव 1089 भवति। सो एतत् स्मरामः चेत् वयं यदा भद्रवर्गनिर्माणं कुर्मः तदा सम्यक् आगच्छति वा इति परिशीलयितुं शक्नुमः। तथा च योगफलं मध्यमकोष्ठसङ्ख्यां च ज्ञातुम् एकसमीकरणं वर्तते। योगफलं भवन्तः ज्ञातुम् इच्छन्ति चेत् मध्यकोष्ठसङ्ख्यां वर्गसङ्ख्यया गुणनं कर्तव्यं। सो 5 × 3 अस्ति, तत् 15 एव, तदेव योगफलमस्ति। पश्यन्तु 9 15 तदेव आगच्छति। अधुना मध्यमकोष्ठसङ्ख्यां ज्ञातुम् इच्छामश्चेत् योगफलं जानीमः। सो 15 बै कोष्ठवर्गसङ्ख्या तत् 3 अस्ति, कोष्ठस्य वर्गमूलं वर्गस्य 3 तदस्ति 5, तदेव मध्ये आगच्छति। सो वयं अस्माकं कृते उदाहरणार्थं 3/3 भद्रवर्गः निर्मातव्यः, योगफलं च एतदस्ति चेत् वयं किं कुर्मः? उदाहरणार्थम् एवं दत्तमिति चिन्तयन्तु। एवम् एकः प्रश्नः दत्तः चेत् सो लेट्स् से 20 इति अस्ति चेत् 3/3 इति अस्ति चेत् वयं 20 × 3 कुर्मः।
तत् किम् आगच्छति षष्ठी एतदेव सम्यक् वा इति पश्यामः 20 × 3 अस्ति षष्ठी सो अत्र अहम् ईस्तः आरम्भं करोमि अत्र द्वे क्षम्यताम् अत्र एतद् मध्यमकोष्ठसङ्ख्या अस्माकं श्रेढ्याः मध्यमसङ्ख्या वर्तते सो अत्र पश्यन्तु 3 × 3 इति कारणात् 1 2 3 4 5 6 7 8 9 इति नवसङ्ख्याः भवन्ति एषा सङ्ख्या 1 2 3 4 पञ्चमसङ्ख्या भवति यतः अत्रापि 4 अस्ति अत्रापि 4 अस्ति सो अत्र वयं कुर्मश्चेत् 19 18 17 16 इति 16 प्रथमसङ्ख्या मैनस् कृतवन्तः एकमेकं 21 22 23 24 एवं 24 अन्तिमसङ्ख्या सो वयं काञ्चित् दिशां स्वीकर्तुं शक्नुमः अहम् ईस्ट् अधुना स्वीकरोमि सो 16 इति स्थापयामि अत्र आगच्छामि 17 अत्र आगच्छामि 18 पादप्रपूरणं 19 क्षम्यताम् ईस्ट् स्वीकृतवन्तः चेत् 19 20 सम्यक् आगच्छति 21 तृतीयनियमम् अत्र गन्तुं न शक्यते 22 अत्र आगच्छामः 23 24 तावदेव अस्माकम् अन्तिमसङ्ख्या लब्धा प्रथमसङ्ख्या लब्धा मध्यमसङ्ख्या अपि लब्धा सो अधुना पश्यन्तु 3 विंशतिः अस्ति द्विवारं विंशतिः अस्ति 40 तथा 50 4 तथा 6 10 50 तथा 10 60 सम्यगेव आगच्छति अस्माकं योगफलं वयं नारायणपण्डित आचार्यस्य नियमान् उपयुज्य अधुना 5×5 भद्रवर्गं साल्व् कुर्मः अधुना प्राची इति स्वीकुर्मः अस्माकम् इष्टाश एकं एव आरम्भं करोमि एकम् अस्य प्रत्याशा वेस्ट् समीपभवनम् अत्र वा गन्तुं शक्यते अहम् अत्र गच्छामि मम एरो एवमस्ति एतत् स्मरामि सो 2 3 अत्र गच्छामि 4 प्रथमनियमः अतः प्रत्याशायाः प्रान्त्यकोष्ठं 4 5 अधुना द्वितीयनियमः पादप्रपूरणं मम कोष्ठस्य इष्टाशायाः प्रत्याशां गच्छामि प्राची तस्य प्रत्याशा पूर्वा सो 6 7 8 अत्र प्रथमनियमः संख्या कोष्ठः नास्ति प्रत्याशा प्रान्तकोष्ठः 9 अत्र प्रथमनियमः कोष्ठः नास्ति प्रत्याशा प्रान्त्यकोष्ठः 10 सो इतः परं द्वितीयनियमः पादप्रपूरणं 11 12 13 14 15 तृतीयनियमः अत्र गच्छामः चेत् किमपि नास्ति एतद् एण्डिङ्ग् अस्ति कार्नर् मध्ये सो पादप्रपूरणम् इष्टाशा प्रत्याशा 16 17 18 19 20 संख्या अस्ति पादप्रपूरणम् 21 22 23 24 25 तथा च वयं श्रेढ्यां या प्रथमा सङ्ख्या अस्ति सा यत्र लिखिता तस्याः एक्स्ट्रीम् एण्ड् मध्ये आपोसिट् या अस्ति सा एव तस्याः श्रेढ्यायाः अन्तिमसङ्ख्या भवति अधुना एतत् सम्यक् अस्ति वा इति पश्यामः 10 10 10 10 10 10 पञ्चवारं 50 1 2 3 पुनः 3 6 10 15 50 तथा 5 अस्ति 65 सो 65 बै अस्माकं कोष्ठसङ्ख्या 5 तत् किमस्ति 13 मध्यममस्ति सो एतत् सम्यक् एव अस्ति अहं द्वितीयलैन् तत् प्रत्याशा प्रान्त्यकोष्ठ समीपभवने ततः इति पङ्क्तितः वैट् स्क्वेर् इति एकां क्रीडां निर्मितवान् सो एतत् कथं क्रीडामि इति वदामि ततः परं कथं निर्मितवान् इति वदामि अस्यां क्रीडायां वर्णद्वयं वर्तते हरितवर्णः कपिशवर्णश्च
अधुना अस्मिन् बोर्ड् मध्ये मांसाहारी मृगाः ये सन्ति एते सर्वे कर्णेषु एव गच्छन्ति, परन्तु मांसाहारी मृगाः इत्युक्ते शार्दूलः लेपर्ड्, कृष्णव्याघ्रः ब्लाक् पैन्थर्, सिंहः लयन्, व्याघ्रः टैगर्, तदनन्तरं चित्रकः चीटा, एते सर्वे पुरतः एव कर्णेषु गन्तुं शक्नुवन्ति। सो अहम् अत्र कपिशवर्णरूपेण क्रीडामि चेत् एते सर्वे एवम् अथवा एवमेव गच्छन्ति, अथवा अहम् एतस्मात् पार्श्वात् क्रीडामि चेत् एते सर्वे एवम् अथवा एवमेव गन्तुं शक्नुवन्ति। सिंहः मात्रं कर्णेषु अत्र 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 चतुर्षु दिक्षु अपि गन्तुं शक्नोति। अनन्तरं शाकाहारी मृगाः चित्रोष्ट्रः चित्ररासभश्च कर्णेषु पृष्ठतः एव गच्छन्ति। सो अहम् अत्र अस्मि चेत् एषः क्रीडा एकवारं प्रथमद्वितीय स्टेप्स् करोमि, भवन्तः अवगच्छन्ति। सो सिंहः प्रथमं कपिशवर्णः एव क्रीडति। सो अधुना सिंहः एवं पृष्ठतः गच्छति, यतः सः कर्णेषु एव गन्तुं शक्नोति चतुर्षु दिक्षु। अधुना तस्य प्रत्याशायाः प्रान्त्यकोष्ठं गच्छति। सो अत्रत्यकोष्ठस्य प्रत्याशा अत्र एव, एतत् नार्त् चेत् एतत् सौत् अस्ति, दक्षिणदिशि। सो तस्य प्रान्त्यकोष्ठं गत्वा कृष्णव्याघ्रं मारयति। अधुना हरितपार्श्वं क्रीडितुम् इच्छति चेत् सः स्वचित्ररासभम् एवं पृष्ठतः एव नयति खलु शाकाहारी मृगाः, अतः एषः एवं पृष्ठतः आगच्छति। अत्र कोष्ठः नास्ति, अतः एतद् नार्त् सौत् चेत् एतद् ईस्ट् अस्ति, ईस्ट्तः सः पूर्वदिशि आगच्छति, वेस्ट्। तदनन्तरम् अत्र स्तम्भे आगच्छति। पिल्लर् मध्ये भवान् प्रथमं सर्वत्र वेगेन गन्तुं शक्नोति एकस्मिन् स्टेप् मध्ये एव, नो चेत् एषः शाकाहारी मृगः मांसाहारी मृगं भवितुं शक्नोति। सो एतस्य विस्थापनं करोति एषः। एतस्मात् कः लाभः? एते शाकाहारी मृगाः मांसाहारी मृगान् मारयितुं न शक्नुवन्ति। मांसाहारी मृगाः शाकाहारी मृगान् मांसाहारी मृगान् अपि मारयन्ति। सो सिंहः यदि अधुना हरितसिंहः कपिशसिंहं मारयति चेत् हरितः जितः। एषा एव मम क्रीडायाः नियमाः। अहम् एतत् कथं निर्मितवान् इति वदामि। प्रथमं यदा अहम् एतत् भद्रगणितं पठित्वा समापितवान्, एतत् बहु रुचिकरम् आसीत्, क्रीडारूपेण भवितुम् अर्हति इति चिन्तितवान्। ततः परम् अहं किञ्चित् ऐडियास् सर्वं कृत्वा शिलाखण्डेषु एतेषां मृगाणां रूपभेदान् सर्वं रचयित्वा पत्रे एतत् बोर्ड् निर्मीय मम पित्रा सह क्रीडित्वा सः सम्यक् अस्ति इति उक्तवान् नियमाः। ततः परम् अहम् अङ्कन्यां सर्वं रचितवान्। ततः परं 3D माडलिङ्ग् सर्वेषां पीसस् कृतवान्। तदनन्तरम् एक दारु फ्याक्ट्री गत्वा एतत् बोर्ड् कर्तयितवान्। तथा च सर्वेषु क्रीडनकेषु पश्यन्ति चेत् कर्णौ तथा पुच्छं विहाय एकमेव समानरूपं भवति। तादृशं बहून् क्रीडनकान् गृहं नीतवान्। तेषां कृते कर्णौ पुच्छं तथा केशः नासिका इत्यादि दत्वा पेण्टिङ्ग् सर्वं कृत्वा एवं कृतवान्। बोर्ड् इत्यस्यापि अहमेव एतान् कोष्ठान् अपि पेण्टिङ्ग् कृत्वा एनां क्रीडाम् इन्वेण्ट् कृतवान्। अस्तु, वयम् अग्रिमविषयं गच्छामः। अस्माकं शास्त्रेषु गणितस्य स्थानं किमस्ति? यथा शिखा मयूराणां नागानां मणयो यथा तद्वद्वेदाङ्गशास्त्राणां गणितं मूर्ध्नि वर्तते। सो यथा अहं रचितवान् मयूराणां शिखा, तद् बहु सुन्दरं तस्य शिरसि वर्तते खलु, तथा नागानां शिरसि मणयः वर्तन्ते खलु, तादृशं वेदाङ्गशास्त्राणाम् इत्यादीनां गणितं मूर्ध्नि शिरसि एव वर्तते। अस्य स्थानं बहु उन्नतमिति वदन्ति। अधुना भवान् गणितज्ञः अस्ति चेत् भवतः कृते कानि लक्षणानि भवन्ति? लघुकरणोहापोहानालस्य ग्रहणधारणोपायैः व्यक्तीकराङ्कविशिष्टैर्गणकोष्ठभिर्गुणैर्ज्ञेयः
एतत् महावीराचार्यस्य गणितसारसङ्ग्रहे अस्ति। सः 9ම शतके एतत् निर्मितवान्। सो अत्र किम् अस्ति चेत् लघुकरणम् एकः प्रश्नः बहु बृहदस्ति चेत् भवान् तत् लघुरूपेण कृत्वा साल्व् कर्तुं शक्नोति ईसिलि। तदनन्तरम् ऊहः गेस्सिङ्ग् सर्व आन्सर्स् भवान् गेस् कर्तव्यं त्वया। अपोहः तद् आन्सर् सम्यक् नास्ति चेत् तत् त्यक्तव्यं, रिजेक्ट् कर्तव्यम्। अनालस्यं भवान् एक बहु इण्ट्रेस्टिङ्ग् कठिनं च प्राब्लं प्राप्तवान् चेत् तत् अय्यो मम एतत् न आवश्यकमिति न त्यक्तव्यं, सम्यक् आलस्यं विना कर्तव्यं। ग्रहणं यत् आचार्यः वदति अथवा श्लोके यदुक्तं तद् भवान् मनसि सम्यक् गृहीतव्यं भवता। धारणं तत्सर्वं मनसि भवेत्, यदा वयं लिखामः तदा आगच्छेत्। उपायः बहु कठिनमेकः प्रश्नः वर्तते चेत् तत्र भवता किं कर्तव्यम् इति उपायं कर्तव्यं। तदनन्तरं व्यक्तीकरणम्। अधुना एक्स् इति एकम् अस्ति चेत् तद् भवता विजुवलैस् कर्तव्यं, तत् एका संख्यारूपेण स्वीकर्तव्यम्। एतदेव गणितज्ञस्य लक्षण अष्टकम्। अधुना अस्माकं भगवद्गीतायां त्रिविधं सुखम् उक्तमस्ति। ते के इति पश्यामः। सुखं इदानीं त्रिविधं शृणु मे भरतर्षभ, अभ्यासाद् रमते यत्र दुःखान्तं च निगच्छति, यत्तदग्रे वृषमिव परिणामे मृतोपमं, तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं, विषयेन्द्रियसंयोगाद् यत्तदग्रे मृतोपमं परिणामे वृषमिव तत्सुखं राजसंस्मृतं, यदग्रे चानुबन्धे च सुखं मोहनमात्मनः, निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम्। अधुना भगवान् कृष्णः वदति सुखम् इदानीं त्रिविधम् अस्ति। अर्जुन शृणोतु किं किम् अस्ति इति। यत् अग्रे यदा वयम् अभ्यासं कुर्मः तस्य अग्रे यत् बहु वृषमिव कठिनमस्ति, तथा परिणामे यदा किञ्चित् भवान् करोति अमृतवत् अस्माकं हितं करोति, तदेव सात्विकं सुखं, सम्यक् तदेव। राजसं सुखमस्ति आरम्भे यत् बहु अमृत इव बहु सुलभमस्ति, भवताम् इन्द्रियाणां कृते बहु इच्छां करोति तद् कृते, परन्तु यदा यदा करोति तद् बहु कठिनं भवति चेत् तदेव राजसं सुखं। तामसं सुखमस्ति आरम्भे अन्तिमे अपि तत् कठिनमेव भवति, तद् भवतः कृते किमपि फलं न ददाति। यः बहु निद्रां कर्तुम् इच्छति, यः तामसिकः अस्ति, तस्य कृते सः एतं सुखम् इच्छति। अधुना मम प्रदर्शिन्याः टापिक् गुरुकुलपद्धति। तत्र गुरुकुले ते सात्विकसुखस्य एव अनुमतिं दास्यन्ति। भवान् यद्यपि एकं कार्यं कर्तुं न इच्छति, तद् बहु कठिनमस्ति चेत् तद् अग्रे अमृतवत् भवतः हितमेव करोति, तदेव सुखं, सात्विकं सुखम्। भवन्तः सर्वेपि श्वःतः अर्थात् सप्तमदिनाङ्कात् 9मदिनाङ्कपर्यन्तम् अखिलभारत अधिवेशनं प्रचलति। सर्वेपि आगच्छन्तु इति प्रार्थये। धन्यवादः। राम राम।